सर्वदुःखनिवारक आर्तत्राण श्रीशिवस्तोत्रम्। क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दैह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया हालाहलाख्यं विषम् निःशङ्कं निजलीलया कवलयन् लोकानररक्षादरात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। क्षेरं स्वादुनिपीयमातुलगृहे गत्वा स्वकीयं गृहं चिरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते। कारुण्यादुपमन्यवे निरवधिं चिराम्बुधिं दत्तवान् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिं मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिगत्य यः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। ऊढं द्रोणजयद्रथादिरथिकैः सैन्यं महत्कौरवं दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्धोषयन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। बालं शैवकुलोद्भवं परिहस स्वज्ञातिपक्षाकुलं खिद्यन्तं तव मूर्ध्नि पुष्पनिचयं दातुं सुमध्यत्करम् दृष्ट्वा नस्य विरिञ्चिरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। सन्त्रस्तेषु पुरासुरासुरभयादिन्द्रादिवृन्दारके स्वारूढो धरणीरथं श्रुतिहयं कृत्वा मुरारिं शरम् रक्षन् यः कृपया समस्तविबुधान् जित्वा पुरारीन् क्षणात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। स्रौतस्मार्तपथे पराङ्गमुखमपि प्रोद्यन्महापातकं विश्वातीतमपत्यमेव गतिरित्यालापयन्तं सकृत् रक्षन् यः करुणापयोधिनिधिरिति प्राप्तप्रसिद्धिः पुरा ह्यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। गाङ्गं वेगमवाप्यमान्यविबुधैः सोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले कारुण्यादवनीतले सुरनदीमापूरयत्पावनीम् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दैह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया हालाहलाख्यं विषम् निःशङ्कं निजलीलया कवलयन् लोकानररक्षादरात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। क्षेरं स्वादुनिपीयमातुलगृहे गत्वा स्वकीयं गृहं चिरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते। कारुण्यादुपमन्यवे निरवधिं चिराम्बुधिं दत्तवान्
आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिं मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिगत्य यः। नेत्राम्भोजसमर्पणेन हरयेऽभीष्टं रथाङ्गं ददौ। आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। ऊढं द्रोणजयद्रथादिरथिकैः सैन्यं महत्कौरवं दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः। पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्धोषयन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। बालं शैवकुलोद्भवं परिहस स्वज्ञातिपक्षाकुलं खिद्यन्तं तव मूर्ध्नि पुष्पनिचयं दातुं सुमध्यत्करम्। दृष्ट्वा नस्य विरिञ्चिरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। सन्त्रस्तेषु पुरासुरासुरभयादिन्द्रादिवृन्दारके स्वारूढो धरणीरथं श्रुतिहयं कृत्वा मुरारिं शरम्। रक्षन् यः कृपया समस्तविबुधान् जित्वा पुरारीन् क्षणात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। स्रौतस्मार्तपथे पराङ्गमुखमपि प्रोद्यन्महापातकं विश्वातीतमपत्यमेव गतिरित्यालापयन्तं सकृत्। रक्षन् यः करुणापयोधिनिधिरिति प्राप्तप्रसिद्धिः पुरा ह्यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। गाङ्गं वेगमवाप्यमान्यविबुधैः सोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले। कारुण्यादवनीतले सुरनदीमापूरयत्पावनीम् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दैह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया हालाहलाख्यं विषम् निःशङ्कं निजलीलया कवलयन् लोकानररक्षादरात्। आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। क्षीरं स्वादुनिपीयमातुलगृहे गत्वा स्वकीयं गृहं क्षीरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते। कारुण्यादुपमन्यवे निरवधिं क्षीराम्बुधिं दत्तवान् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिं मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिगत्य यः। नेत्राम्भोजसमर्पणेन हरयेऽभीष्टं रथाङ्गं ददौ। आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। ऊढं द्रोणजयद्रथादिरथिकैः सैन्यं महत्कौरवं दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः। पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्धोषयन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः।
बालं शैवकुलोद्भवं परिहस स्वज्ञातिपक्षाकुलं खिद्यन्तं तव मूर्ध्नि पुष्पनिचयं दातुं सुमध्यत्करम् दृष्ट्वा नस्य विरिञ्चिरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः सन्त्रस्तेषु पुरासुरासुरभयादिन्द्रादिवृन्दारके स्वारूढो धरणीरथं श्रुतिहयं कृत्वा मुरारिं सरम् रक्षन् यः कृपया समस्तविबुधान् जित्वा पुरारीन् क्षणात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः स्रौतस्मार्तपथे पराङ्गमुखमपि प्रोद्यन्महापातकम् विश्वातीतमपत्यमेव गतिरित्यालापयन्तं सकृत् रक्षन् यः करुणापयोधिनिधिरिति प्राप्तप्रसिद्धिः पुरा ह्यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः गाङ्गं वेगमवाप्यमान्यविबुधैः सोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले कारुण्यादवनीतले सुरनदीमापूरयत्पावनीम् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दैह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया हालाहलाख्यं विषं निःशङ्कं निजलीलया कवलयन् लोकानररक्षादरात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः क्षीरं स्वादुनिपीयमातुलगृहे गत्वा स्वकीयं गृहं क्षीरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते कारुण्यादुपमन्यवे निरवधिं क्षीराम्बुधिं दत्तवान् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिं मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिगत्य यः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः ऊढं द्रोणजयद्रथादिरथिकैः सैन्यं महत्कौरवं दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्धोषयन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः बालं शैवकुलोद्भवं परिहस स्वज्ञातिपक्षाकुलं खिद्यन्तं तव मूर्ध्नि पुष्पनिचयं दातुं सुमध्यत्करम् दृष्ट्वा नस्य विरिञ्चिरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः सन्त्रस्तेषु पुरासुरासुरभयादिन्द्रादिवृन्दारके स्वारूढो धरणीरथं श्रुतिहयं कृत्वा मुरारिं सरम् रक्षन् यः कृपया समस्तविबुधान् जित्वा पुरारीन् क्षणात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः स्रौतस्मार्तपथे पराङ्गमुखमपि प्रोद्यन्महापातकम्
विश्वातीतमपत्यमेव गतिरित्यालापयन्तं सकृत् रक्षन् यः करुणापयोधिनिधिरिति प्राप्तप्रसिद्धिः पुरा ह्यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः गाङ्गं वेगमवाप्यमान्यविबुधैः सोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले कारुण्यादवनीतले सुरनदीमापूरयत्पावनीम् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दैह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया हालाहलाख्यं विषं निःशङ्कं निजलीलया कवलयन् लोकानररक्षादरात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः क्षीरं स्वादुनिपीयमातुलगृहे गत्वा स्वकीयं गृहं क्षीरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते कारुण्यादुपमन्यवे निरवधिं क्षीराम्बुधिं दत्तवान् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिं मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिगत्य यः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः ऊढं द्रोणजयद्रथादिरथिकैः सैन्यं महत्कौरवं दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्धोषयन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः बालं शैवकुलोद्भवं परिहस स्वज्ञातिपक्षाकुलं खिद्यन्तं तव मूर्ध्नि पुष्पनिचयं दातुं सुमध्यत्करम् दृष्ट्वा नस्य विरिञ्चिरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः सन्त्रस्तेषु पुरासुरासुरभयादिन्द्रादिवृन्दारके स्वारूढो धरणीरथं श्रुतिहयं कृत्वा मुरारिं शरम् रक्षन् यः कृपया समस्तविबुधान् जित्वा पुरारीन् क्षणात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः स्रौतस्मार्तपथे पराङ्गमुखमपि प्रोद्यन्महापातकम् विश्वातीतमपत्यमेव गतिरित्यालापयन्तं सकृत् रक्षन् यः करुणापयोधिनिधिरिति प्राप्तप्रसिद्धिः पुरा ह्यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः गाङ्गं वेगमवाप्यमान्यविबुधैः सोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले कारुण्यादवनीतले सुरनदीमापूरयत्पावनीम् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दैह्यमानान् सुरान्
ब्रह्मादीनवलोक्य यः करुणया हालाहलाख्यं विषं निःशङ्कं निजलीलया कवलयन् लोकानररक्षादरात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः क्षेरं स्वादु निपीयमातुलगृहे गत्वा स्वकीयं गृहं चिरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते कारुण्यादुपमन्यवे निरवधिं चिराम्बुधिं दत्तवान् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिं मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिगत्य यः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः ऊढं द्रोणजयद्रथादिरथिकैः सैन्यं महत्कौरवं दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्धोषयन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः बालं शैवकुलोद्भवं परिहस स्वज्ञातिपक्षाकुलं खिद्यन्तं तव मूर्ध्नि पुष्पनिचयं दातुं सुमध्यत्करं दृष्ट्वा नस्य विरिञ्चिरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः सन्त्रस्तेषु पुरासुरासुरभयादिन्द्रादिवृन्दारके स्वारूढो धरणीरथं श्रुतिहयं कृत्वा मुरारिं सरं रक्षन् यः कृपया समस्तविबुधान् जित्वा पुरारीन् क्षणात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः स्रौतस्मार्तपथे पराङ्गमुखमपि प्रोद्यन्महापातकं विश्वातीतमपत्यमेव गतिरीत्यालापयन्तं सकृत् रक्षन् यः करुणापयोधिनिधिरिति प्राप्तप्रसिद्धिः पुरा ह्यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः गाङ्गं वेगमवाप्यमान्यविबुधैः सोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले कारुण्यादवनीतले सुरनदीमापूरयत्पावनीम् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दैह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया हालाहलाख्यं विषं निःशङ्कं निजलीलया कवलयन् लोकानररक्षादरात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः क्षेरं स्वादु निपीयमातुलगृहे गत्वा स्वकीयं गृहं चिरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते कारुण्यादुपमन्यवे निरवधिं चिराम्बुधिं दत्तवान् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिं
मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिगत्य यः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ। आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। ऊढं द्रोणजयद्रथादिरथिकैः सैन्यं महत्कौरवम् दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः। पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्धोषयन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। बालं शैवकुलोद्भवं परिहस स्वज्ञातिपक्षाकुलं खिद्यन्तं तव मूर्ध्नि पुष्पनिचयं दातुं सुमध्यत्करम्। दृष्ट्वा नस्य विरिञ्चिरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। सन्त्रस्तेषु पुरासुरासुरभयादिन्द्रादिवृन्दारके स्वारूढो धरणीरथं श्रुतिहयं कृत्वा मुरारिं शरम्। रक्षन् यः कृपया समस्तविबुधान् जित्वा पुरारीन् क्षणात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। स्रौतस्मार्तपथे पराङ्गमुखमपि प्रोद्यन्महापातकम् विश्वातीतमपत्यमेव गतिरित्यालापयन्तं सकृत्। रक्षन् यः करुणापयोधिनिधिरिति प्राप्तप्रसिद्धिः पुरा ह्यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। गाङ्गं वेगमवाप्यमान्यविबुधैः सोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले। कारुण्यादवनीतले सुरनदीमापूरयत्पावनीम् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दैह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया हालाहलाख्यं विषम् निःशङ्कं निजलीलया कवलयन् लोकानररक्षादरात्। आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। क्षीरं स्वादुनिपीयमातुलगृहे गत्वा स्वकीयं गृहं क्षीरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते। कारुण्यादुपमन्यवे निरवधिं क्षीराम्बुधिं दत्तवान् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिं मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिगत्य यः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ। आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। ऊढं द्रोणजयद्रथादिरथिकैः सैन्यं महत्कौरवम् दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः। पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्धोषयन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। बालं शैवकुलोद्भवं परिहस स्वज्ञातिपक्षाकुलं खिद्यन्तं तव मूर्ध्नि पुष्पनिचयं दातुं सुमध्यत्करम्।
दृष्ट्वा नस्य विरिञ्चिरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः सन्त्रस्तेषु पुरासुरासुरभयादिन्द्रादिवृन्दारके स्वारूढो धरणीरथं श्रुतिहयं कृत्वा मुरारिं शरम् रक्षन् यः कृपया समस्तविबुधान् जित्वा पुरारीन् क्षणात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः स्रौतस्मार्तपथे पराङ्गमुखमपि प्रोद्यन्महापातकम् विश्वातीतमपत्यमेव गतिरीत्यालापयन्तं सकृत् रक्षन् यः करुणापयोधिनिधिरिति प्राप्तप्रसिद्धिः पुरा ह्यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः गाङ्गं वेगमवाप्यमान्यविबुधैः सोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले कारुण्यादवनीतले सुरनदीमापूरयत्पावनीम् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दैह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया हालाहलाख्यं विषम् निःशङ्कं निजलीलया कवलयन् लोकानररक्षादरात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः क्षीरं स्वादुनिपीयमातुलगृहे गत्वा स्वकीयं गृहं क्षीरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते कारुण्यादुपमन्यवे निरवधिं क्षीराम्बुधिं दत्तवान् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिं मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिगत्य यः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः ऊढं द्रोणजयद्रथादिरथिकैः सैन्यं महत्कौरवं दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्धोषयन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः बालं शैवकुलोद्भवं परिहस स्वज्ञातिपक्षाकुलं खिद्यन्तं तव मूर्ध्नि पुष्पनिचयं दातुं सुमध्यत्करम् दृष्ट्वा नस्य विरिञ्चिरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः सन्त्रस्तेषु पुरासुरासुरभयादिन्द्रादिवृन्दारके स्वारूढो धरणीरथं श्रुतिहयं कृत्वा मुरारिं शरम् रक्षन् यः कृपया समस्तविबुधान् जित्वा पुरारीन् क्षणात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः स्रौतस्मार्तपथे पराङ्गमुखमपि प्रोद्यन्महापातकम् विश्वातीतमपत्यमेव गतिरीत्यालापयन्तं सकृत् रक्षन् यः करुणापयोधिनिधिरिति प्राप्तप्रसिद्धिः पुरा
ह्यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। गाङ्गं वेगमवाप्यमान्यविबुधैः सोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले। कारुण्यादवनीतले सुरनदीमापूरयत्पावनीम् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दैह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया हालाहलाख्यं विषं निःशङ्कं निजलीलया कवलयन् लोकानररक्षादरात्। आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। क्षीरं स्वादुनिपीयमातुलगृहे गत्वा स्वकीयं गृहं क्षीरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते। कारुण्यादुपमन्यवे निरवधिं क्षीराम्बुधिं दत्तवान्। आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिं मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिगत्य यः। नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ। आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। ऊढं द्रोणजयद्रथादिरथिकैः सैन्यं महत्कौरवं दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः। पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्धोषयन्। आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। बालं शैवकुलोद्भवं परिहस स्वज्ञातिपक्षाकुलं खिद्यन्तं तव मूर्ध्नि पुष्पनिचयं दातुं सुमध्यत्करम्। दृष्ट्वा नस्य विरिञ्चिरम्यनगरे पूजां त्वदीयां भजन्। आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। सन्त्रस्तेषु पुरासुरासुरभयादिन्द्रादिवृन्दारके स्वारूढो धरणीरथं श्रुतिहयं कृत्वा मुरारिं शरम्। रक्षन् यः कृपया समस्तविबुधान् जित्वा पुरारीन् क्षणात्। आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। स्रौतस्मार्तपथे पराङ्गमुखमपि प्रोद्यन्महापातकम् विश्वातीतमपत्यमेव गतिरित्यालापयन्तं सकृत्। रक्षन् यः करुणापयोधिनिधिरिति प्राप्तप्रसिद्धिः पुरा। ह्यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। गाङ्गं वेगमवाप्यमान्यविबुधैः सोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले। कारुण्यादवनीतले सुरनदीमापूरयत्पावनीम् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दैह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया हालाहलाख्यं विषं निःशङ्कं निजलीलया कवलयन् लोकानररक्षादरात्।
आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः क्षीरं स्वादु निपीयमातुलगृहे गत्वा स्वकीयं गृहं चिरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते कारुण्यादुपमन्यवे निरवधिं चिराम्बुधिं दत्तवान् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिं मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिगत्य यः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः ऊढं द्रोणजयद्रथादिरथिकैः सैन्यं महत्कौरवं दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्धोषयन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः बालं शैवकुलोद्भवं परिहस स्वज्ञातिपक्षाकुलं खिद्यन्तं तव मूर्ध्नि पुष्पनिचयं दातुं सुमध्यत्करं दृष्ट्वा नस्य विरिञ्चिरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः सन्त्रस्तेषु पुरासुरासुरभयादिन्द्रादिवृन्दारके स्वारूढो धरणीरथं श्रुतिहयं कृत्वा मुरारिं शरं रक्षन् यः कृपया समस्तविबुधान् जित्वा पुरारीन् क्षणात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः स्रौतस्मार्तपथे पराङ्गमुखमपि प्रोद्यन्महापातकं विश्वातीतमपत्यमेव गतिरित्यालापयन्तं सकृत् रक्षन् यः करुणापयोधिनिधिरिति प्राप्तप्रसिद्धिः पुरा ह्यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः गाङ्गं वेगमवाप्यमान्यविबुधैः सोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले कारुण्यादवनीतले सुरनदीमापूरयत्पावनीम् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः आर्तत्राणस्तोत्रं सम्पूर्णम्।